नमो नमः। न्यायसिद्धान्तमुक्तावल्याः पाठे भवतां समेषां पुनः स्वागतम्। विगतदिने तेजोनिरूपणं प्रचलति स्म। तत्रैव सुवर्णस्य तैजसत्वे किं मानम् इति प्रश्नम् उपस्थाप्य तस्य प्रश्नस्य समाधानकथनमुखेन एका प्रक्रिया प्रदर्शिता। इदानीं तावत् अपरापि प्रक्रिया तत्रैव प्रदर्श्यते। तथा हि अपरे तु इति रीत्या सा द्वितीया प्रक्रिया प्रदर्श्यते। ते तावत् एवं वदन्ति यत् पीतिमाश्रयः पृथिवी भवति। पीतिमाश्रयः यः अस्ति सः वस्तुतः तैजसः नास्ति, यतोहि पीतवर्णः पृथिव्यामेव विद्यते। अतएव पीतिमाश्रयस्य अत्यन्त अग्निसंयोगेपि पूर्वरूप अपरावृत्तिदर्शनात् तत्प्रतिबन्धकं विजातीय द्रवद्रव्यं कल्प्यते। तथा च एवं कल्पना विधीयते यत् पीतिमाश्रयः यः अस्ति सः अत्यन्ताग्निसंयोगे सत्यपि स्वकीयं पूर्वं रूपं त्यक्त्वा रूपान्तरं नैव आदत्ते। पूर्वरूपस्य परावृत्तिर्न भवति, पूर्वरूपस्य विनाशो न भवति, अपररूपस्य उत्पत्तिश्च न भवति। तर्हि पीतिमाश्रयस्य अत्यन्ताग्निसंयोगेपि पूर्वरूप अपरावृत्तिदर्शनात् तत्प्रतिबन्धकं, कस्य प्रतिबन्धकं? पूर्वरूपपरावृत्तिप्रतिबन्धकं विजातीय द्रवद्रव्यं कल्प्यते। कुतो न तस्य पूर्वरूपपरावृत्तिर्भवति? तत्र कारणमेवमाह यत् विजातीय द्रवद्रव्यसंयोगवशात् तस्य पीतिमाश्रयस्य रूपपरावृत्तिर्न भवति। तत्र अनुमानाकारम् इदानीं प्रदर्शयति ग्रन्थकारः। तथा हि अत्यन्ताग्निसंयोगी पीतिमगुरुत्वाश्रयः विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयुक्तः। अत्यन्ताग्निसंयोगे सत्यपि पूर्वरूप विजातीयरूपानधिकरणत्वात् जलमध्यस्थ पीतपटवत्। तथा च अनुमानाकारः एवं संवृत्तः। अत्यन्ताग्निसंयोगी पीतिमगुरुत्वाश्रयः विजातीय, इदं तावत् अत्यन्ताग्निसंयोगः पीतिमगुरुत्वाश्रयः इति कथनेन अस्य पक्षत्वं द्योतितं भवति। अयं तावत् पक्षः। अत्यन्ताग्निसंयोगिनं पीतिमगुरुत्वाश्रयं पक्षीकृत्य तत्र विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयोगः साध्यते। तत्र हेतुविधिया किम् उपस्थाप्यते? अत्यन्ताग्निसंयोगे सत्यपि पूर्वरूपविजातीयरूपानधिकरणत्वम्। तथा च पक्षः साध्यं हेतुश्च अनया रीत्या विभागः एवं करणीयः। अत्यन्ताग्निसंयोगी पीतिमगुरुत्वाश्रयः पक्षीभूतः, विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयोगः साधनीयः। अत्यन्ताग्निसंयोगे सत्यपि पूर्वरूपविजातीयरूपानधिकरणत्वं हेतुः। तत्र उदाहरणम् उच्यते जलमध्यस्थपीतपटवत्। जलमध्यस्थः पीतपटः तथा च जलमध्यस्थः पीतपटः यदि अत्यन्तानलसंयोगी भवति तदानीमपि तत्र रूपान्तरोत्पत्तिर्न दृश्यते।
तावत् कालं रूपान्तरोत्पत्तिर्न दृश्यते यावत् कालं तत्र जलं विद्यते। जलस्य अभावे तु जलं विना यदि तत्र अग्निसंयोगः भवति तर्हि त्वरितमेव पीतपटस्य रूपान्तरम् उत्पन्नं भवति। पीतपटे रूपान्तरम् उत्पन्नं भवति, यतोहि तत्र पटः ज्वलितः भवति। अग्निना ज्वलितः सन् तस्य रूपस्य परावृत्तिर्जायते। तर्हि पूर्वरूप परावृत्तिस्तत्र दृश्यते। कदा अग्निसंयोगः भवति, परन्तु यावत् कालं तत्र जलमस्ति तावत् कालं तत्र रूपपरावृत्तिर्न भवति। पुनश्च तत्र एकम् एव उदाहरणमस्ति इति न, अन्यान्यपि उदाहरणानि तत्र अवगन्तुं शक्यन्ते। यथा तावत् दुग्धं भवति, दुग्धे यावत् कालं जलं भवति तावत् कालं तत्र दुग्धस्य रूपपरावृत्तिर्न भवति, अत्यन्ताग्निसंयोगे सत्यपि। यथा यथा तत्र जलस्य हानिर्जायते, जलस्य न्यूनता भवति, तथा तथा तत्र रूपपरावृत्तिर्भवति। तर्हि इदम् उदाहरणं यदस्ति तत्र अन्यान्यपि उदाहरणानि स्वयमपि अवगन्तव्यानि। तर्हि पूर्वरूप अत्यन्ताग्निसंयोगे सत्यपि पूर्वरूपविजातीयरूपानधिकरणत्वं विद्यते पीतिमगुरुत्वाश्रये। तत्र पीतिमगुरुत्वाश्रये अत्यन्ताग्निसंयोगे सत्यपि पूर्वरूपविजातीयरूपानधिकरणत्वम् अस्ति। यतोहि अत्यन्तं सन्दीपितेपि अत्यन्तं संतापितेपि सुवर्णे पूर्वरूप परावृत्तिर्न जायते। दग्धं दग्धं पुनरपि पुनः काञ्चनं काञ्चवर्णम् एवम् उच्यते। तर्हि काञ्चनं सर्वथा काञ्चवर्णमेव भवति, दग्धं दग्धं पुनरपि पुनः। तर्हि तत्र पूर्वरूप परावृत्तिर्न जायते। कुतो न जायते? तत्र कारणं किम्? यतोहि पीतरूपं यदस्ति तत्पीतरूपं पार्थिवं, पीतरूपस्य पार्थिवत्वनियमात्। तर्हि पीतरूपे परावृत्तिः कथं न भवति? यतोहि तत्र किमपि विजातीयं द्रवद्रव्यं संयुक्तमस्ति, अत एव तत्र रूपपरावृत्तिर्न जायते। यथा पटे रूपपरावृत्तिर्न भवति यावत् कालं तत्र द्रवद्रव्यसंयोगः अस्ति जलस्य विजातीयद्रवद्रव्यं, विजातीयद्रवद्रव्यस्य संयोगः। विजातीयद्रवद्रव्यं भवति तत्र जलं, यतोहि पटः पार्थिवः, तत्र विजातीयद्रवद्रव्यं भवति जलं, जलस्य संयोगः अस्ति। जलसंयोगे सत्यपि तत्र पूर्वरूपपरावृत्तिर्न जायते। अस्माद्धेतोः तथैव अत्रापि पूर्वरूपपरावृत्तिर्न जायते इति कारणात्, इति हेतोः इदम् अत्रापि अवगन्तव्यं यत् अत्रापि किञ्चित् विजातीयं द्रवद्रव्यम् अस्ति। कस्यचन विजातीयद्रवद्रव्यस्य संयोगः विद्यते। वस्तुतस्तु कस्यचन विजातीयद्रवद्रव्यस्य संयोगः अस्ति, अस्मादेव हेतोस्तत्र पूर्वरूपपरावृत्तिर्न भवति इति न, अपि तु तस्य द्रवद्रव्यस्य रूपप्रतिबन्धकत्वमपि अपेक्षितं, विजातीयरूपप्रतिबन्धकत्वम् अपेक्षितं। तर्हि तद् द्रवद्रव्यं विजातीयरूपप्रतिबन्धकमस्ति। अत एव विजातीयरूपप्रतिबन्धकद्रवद्रव्यसंयोगः तत्र अत्र साध्यते। तथा च विजातीय रूपप्रतिबन्धक द्रवद्रव्यत्वेन तत्र पीतिमगुरुत्वाश्रये कस्यचन द्रव्यस्य सिद्धिर्भवति, पृथिव्यतिरिक्तस्य द्रव्यस्य सिद्धिर्भवति। तर्हि पृथिव्यतिरिक्तस्य द्रव्यस्य सिद्धिर्भवति, तर्हि किं द्रव्यं तद्भवेत्? जलीयं तु न भवितुमर्हति, वायवीयं न भवितुमर्हति, आकाशरूपमपि न, आत्मरूपमपि न, एतत् सर्वमपि निरस्तं। तर्हि केवलं तैजसमेव तद् भवितुमर्हति इति हेतोः। अनया रीत्या तस्य तैजसत्वसिद्धिर्भवति।
तस्य च पृथिवी जलभिन्नस्य तेजस्तेजस्त्वनियमात् तदेवाह तस्य पृथिवी जलभिन्नस्य तेजस्त्वनियमात् तस्य अर्थात् तस्य द्रवद्रव्यस्य पृथिवी जलभिन्नस्य तद्द्रवद्रव्यं पृथिवी जलभिन्नमस्ति अतएव पृथिवी जलभिन्नस्य तस्य द्रवद्रव्यस्य तैजसत्वं सिद्धं भवति। तर्हि अनया रीत्यापि सुवर्णस्य तैजसत्वं सिद्ध्यति इति अभिप्रायः इति सिद्धान्तपक्षः। इदानीं तावत् तेजो निरूपणानन्तरं वायुनिरूपणं प्रारभते ग्रन्थकारः। अपाकजो नुष्णाशीतस्पर्शस्तु पवने मतः। तत्र प्रथममाह कीदृशः स्पर्शः पवने अस्ति? अपाकजः अनुष्णाशीतस्पर्शः। अपाकजः अनुष्णाशीतस्पर्शः पवने मतः। तर्हि एतादृशः पाकजन्यः यः न भवति, पुनश्च उष्णोपि नास्ति शीतोपि नास्ति, अनुष्णाशीतः, अनुष्णः अशीतः, योऽयं स्पर्शः सः अनुष्णः अशीतश्च। तर्हि तादृशः स्पर्शः पवने मतः, पवने स्वीकृतः। तिर्यग्गमनवान् एषः ज्ञेयः स्पर्शादिलिङ्गकः। तर्हि पुनश्च तस्य किमपि अन्यदपि वैशिष्ट्यमाह। एषः वायुः तिर्यग्गमनवान्, तिर्यग्गमनं करोति। पुनश्च स्पर्शादिलिङ्गकः, स्पर्शादिलिङ्गेन वायुः अनुमीयते, अर्थात् वायुः प्रत्यक्षसिद्धः न भवति, अपितु स्पर्शादिना लिङ्गेन वायोरनुमितिः क्रियते। अथ च अग्रेप्याह पूर्ववन् नित्यताद्युक्तं देहव्यापित्वगिन्द्रियं। पूर्ववत् नित्यतादियुक्तं, पूर्ववत् नित्यतादि, पूर्ववत् यथा उक्तमस्ति तथैव नित्यतादि। अथ च देहव्यापि त्वगिन्द्रियं, त्वगिन्द्रियं तावत् कीदृशं भवति? देहव्यापि भवति। समग्रमपि देहं इदमिन्द्रियं व्याप्नोति, अतएवाह देहव्यापि त्वगिन्द्रियम् इति। इदानीं तावत् व्याख्यायां प्रोच्यते न्यायसिद्धान्तमुक्तावल्यां वायुं निरूपयति अपाकज इति। अनुष्णाशीतस्पर्शश्च पृथिव्यामपि सत्त्वादुक्तम् अपाकज इति। तर्हि अनुष्णाशीतस्पर्शः पृथिव्यामपि विद्यते, पृथिव्यामपि अनुष्णाशीतस्पर्शः विद्यते, अतएव एवमाह अपाकज इति। तथा च यद्यपि पश्यतु चत्वारि स्पर्शवन्तिः इति पूर्वं प्रोक्तमासीत्। चत्वारि द्रव्याणि तादृशानि भवन्ति यत्र स्पर्शः विद्यते, पृथिवी जलं तेजः वायुश्चेति। तत्र जले शीत एव स्पर्शः, तेजसि उष्ण एव स्पर्शः, पृथिव्यां वायौ च अनुष्णाशीतस्पर्शः। परन्तु पृथिवी वायोः किमन्तरमस्ति? को भेदः? तत्राह पृथिव्यां तावत् अनुष्णाशीतस्पर्शः पाकजः भवति, वायौ तु अनुष्णाशीतस्पर्शः अपाकजः भवति। अपाकजः नाम पाकान्नैव जायते, पाकात् जायते इति पाकजः, न पाकजः अपाकजः, अर्थात् पाकज भिन्नः। तदेवाह अनुष्णाशीतस्पर्शस्य पृथिव्यामपि सत्त्वादुक्तम् अपाकज इति। अपाकजः स्पर्शः केवलम् अपाकजस्पर्श इत्येव प्रोक्तं स्यात् तर्हि जलेपि अतिव्याप्तिः स्यात्। जले हि न केवलं जले किन्तु तेजस्यपि अतिव्याप्तिः स्यात्। यतो हि जले तेजसि च यः स्पर्शः भवति स अपाकजः भवति। अतएव अनुष्णाशीत इति पदमपि तत्र योजितम्। यदि तावद् अनुष्णाशीतस्पर्श इति पदं न योजितं स्यात्, यदि केवलम् अनुष्णाशीतस्पर्श इति पदं योजितं स्यात् तर्हि पृथिव्याम् अतिव्याप्तिर्भवेत्। यतो हि पृथिव्यामपि अनुष्णाशीतस्पर्शः अस्ति, वायावपि अनुष्णाशीतस्पर्शः अस्ति, अतएव आह अपाकजः।
तर्हि पृथिव्यां पाकजः अनुष्णाशीतस्पर्शः, वायौ तु अपाकजः अनुष्णाशीतस्पर्शः इति पृथिव्याः व्यावृत्तिर्भवति। तदेवाह अत्र एतेन वायवीयो विजातीयस्पर्शो दर्शितः। अनया रीत्या अनेन क्रमेण किं प्रतिपादितं भवति? वायवीयः विजातीयस्पर्शः दर्शितः भवति। वायवीयः वायुसम्बन्धितः वायुसम्बद्धः विजातीयस्पर्शः प्रदर्शितः भवति। तज्जनकतावच्छेदकं वायुत्वमिति भावः। तज्जनकतावच्छेदकम् अर्थात् विजातीय एतादृश विजातीय स्पर्शजनकतावच्छेदकतया वायुत्वजाति सिद्धिर्भवति इति अभिप्रायः। तथा च अपाकज अनुष्णाशीत स्पर्श समवाय कारणतावच्छेदकतया वायुत्वजाति सिद्धिः इति कथनस्य अभिप्रायः विद्यते। अत्रापि पूर्वोक्तरीत्या एव अवगन्तव्यम्। यतो हि अनुष्णासीत अपाकज स्पर्श समवाय कारणतावच्छेदकतया यदि वायुत्वजातिः सिद्ध्यति तर्हि सा वायुत्वजातिः परमाणुरूपेऽपि वायौ भविष्यति। तथा च परमाणुरूपस्यापि वायोः तादृशसमवायिकारणत्वनियमः समवायिकारणत्वे यदि नियमः अस्ति चेत् तर्हि तस्यापि अपाकज अनुष्णाशीतस्पर्शं प्रति कारणत्वं भवेत्। तर्हि समवायिकारणत्वं यदा भवति तर्हि स्वयं तस्मिन्नेव विद्यमानः यः गुणः तं प्रति द्रव्यस्य समवायिकारणत्वं भवति। तर्हि वायौ विद्यमानः यः स्पर्शः तं स्पर्शं प्रति वायोः समवायिकारणत्वं भवति। तथा च अत्र परमाण्वात्मके वायौ विद्यमानः यः अपाकजः अनुष्णाशीतस्पर्शः तं प्रति परमाणुरूपस्य वायोः समवायिकारणत्वं सिद्धं भवेत्। एतच्च असङ्गतं भवति। कुतः? नित्यत्वात् परमाणोः, पुनश्च परमाणुगतस्य रूपस्यापि नित्यत्वात्, परमाणुगतस्य स्पर्शस्यापि नित्यत्वात्। अपाकजः अयम् अनुष्णाशीतस्पर्शः यः परमाणु विद्यते सः नित्यः एव, स उत्पन्नः न भवति, तस्य समवायिकारणं किमपि नास्ति। अतएव यथा पूर्वं प्रतिपादितं तयैव रीत्या अत्रापि अवगन्तव्यम्। यथा जलनिरूपणावसरे तेजोनिरूपणावसरे प्रतिपादितं तथैव अत्रापि अवगन्तव्यं। कथं तावत्? यथा अनुष्णाशीत अपाकजस्पर्शं प्रति समवायसम्बन्धेन अपाकज अनुष्णाशीतस्पर्शं प्रति समवायसम्बन्धेन तादात्म्यसम्बन्धेन जन्यवायुः कारणम्। तर्हि अनया रीत्या जन्यवायोः समवायिकारणत्वं सिद्धं भवति। तादृशकारणतावच्छेदकतया जन्यवायुत्वजातिः सिद्धा भवति। पुनश्च जन्यवायुं प्रति समवायिकारणं भवति वायुः। अतएव जन्यवायुसमवायिकारणतावच्छेदकतया वायुत्वजातिसिद्धिर्भवति। अनया रीत्या वायुत्वजातिसिद्धिर्भविष्यति इति अभिप्रायः। परन्तु पूर्वमपि तथा प्रदर्शितम्, अतएव एतदेव मनसि निधाय ग्रन्थकृता तथा व्याख्यातं नास्ति। तज्जनकतावच्छेदकं वायुत्वम् इति भावः इति संक्षेपेण उक्त्वा ग्रन्थकारः विरराम। पुनश्च अग्रे यदुक्तमस्ति तिर्यग्गमनवान् एष ज्ञेयः स्पर्शादिलिङ्गकः, एष नाम वायुः, वायुः तिर्यग्गमनवान्। तर्हि वायुः स्पर्शादिलिङ्गकः, वायुः स्पर्शादिलिङ्गेन अनुमीयते। स्पर्शादिकं लिङ्गविधया हेतुविधया समुपस्थाप्य वायुः अनुमितो भवति। तथा च अनुमानाकारः एवं भवति। वायुर्हि स्पर्शशब्दधृतिकम्पैरनुमीयते। कथमनुमीयते?
स्पर्शेण अनुमीयते, शब्देन अनुमीयते, धृत्या अनुमीयते, कंपेन च अनुमीयते। तथा च एवं विद्यते तावत् अनुमान प्रयोगः अवगन्तुं शक्यते। तथा ही स्पर्शेन स्पर्शः यः भवति रूपवती रूपवान् रूपवत् यद्द्रव्यमस्ति तस्मिन् द्रव्ये असमवेतः अयं स्पर्शः, अर्थात रूपवती द्रव्ये असत्यपि प्रतीयमानः यः स्पर्शः। यथा यदा भवान् उपविष्टः अस्ति, विद्युद्व्यजनं प्रचलति, फैन् इति उच्यते आङ्ग्लभाषायां। यदा फैन् प्रचलति, विद्युद्व्यजनं प्रचलति, तदा तस्य वायोः तेन विद्युद्व्यजनेन उत्पन्नः यः वायोः प्रवाहः, सः वायुप्रवाहः यदा अस्माकं शरीरेण संपृक्तो भवति, स्पृष्टो भवति, तदा वायोः स्पर्शः अनुभूतः भवति। तत्र तु एवमपि प्रतीयते यत् कस्यचन रूपी द्रव्यस्य सः स्पर्शः नास्ति, अपि तु अरूपी द्रव्यस्यैव अयं स्पर्शः। यद्द्रव्यं रूपवत् नास्ति तस्य द्रव्यस्यैव इदम् अयं स्पर्शः भवति। तर्हि अरूपस्पर्श, अरूपी यद्द्रव्यमस्ति तस्य अरूपी द्रव्यस्य यः स्पर्शः, सः स्पर्शः कुत्रचित् द्रव्ये आश्रितः, तथा च कुत्रचित् द्रव्ये आश्रितः स्पर्शत्वात्, पृथिव्यादि संवेत स्पर्शवत्। यथा घटादिषु पृथिव्यादिषु समवेतः यः स्पर्शः, सः स्पर्शः कुत्रचित् समवेतः भवति, कुत्रचित् आश्रितः भवति। तथैव रूपवति द्रव्ये असमवेतः यः स्पर्शः, सोऽयं स्पर्शः अपि कुत्रचित् द्रव्ये समवेतः। तर्हि यस्मिन् द्रव्ये समवेतः तस्य द्रव्यस्यैव नाम भवति वायुरिति। अनया रीत्या स्पर्शहेतुना वायोः अनुमानं विधीयते। तथैव तावत् शब्देनापि, विलक्षणशब्देनापि। कथं विलक्षणशब्देन? असति रूपवद्द्रव्याभिघाते जायमानः यः शब्दः, स शब्दः द्रव्यसंयोगजन्यः, घटादिद्रव्यसंयोगवत्, घटादिद्रव्यसंयोग सत्त्वे जायमान शब्दवत्। तर्हि अनया रीत्या तत्रापि अनुमीयते। यतोहि शब्दः यः भवति सः शब्दः त्रिविधः भवति। एकः शब्दः भवति संयोगजः, अपरः भवति विभागजः, तृतीयः भवति शब्दजः। तर्हि यदि कुत्रचित् एतत् निश्चितमस्ति यदयं शब्दः विभागजः नास्ति अथ च शब्दजः नास्ति, तर्हि एतदावश्यकं यत् स शब्दः संयोगज एव भवेत्। पुनश्च यदि कस्यचन रूपवतः द्रव्यस्य संयोगस्तत्र नास्ति, तर्हि अरूपी द्रव्यस्यैव संयोगः तत्र विद्यते इति स्वीकर्तव्यम्। अर्थात् अरूपी द्रव्य संयोगजन्यः सः भवति इति स्वीकर्तव्यम्। तदेवाह अनया रीत्या, तथा च अत्र अनुमानाकारः व्याख्याकृतभिः प्रदर्श्यते। रूपवत् असति रूपवद् द्रव्याभिघाते पर्णादिषु जायमानः यः शब्दसन्तानः, सः स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः। कुतः? अविभज्यमान अवयवद्रव्य संबंधी शब्दसन्तानत्वात्। अविभज्यमान अवयव द्रव्य संबंधी शब्दसन्तानत्वात्। तथा च यत्र वायु संबंधे सति शब्दः उत्पन्नः भवति, सोऽयं शब्दः
अवयवानां विभागात् नैव जायते। यथा पश्यतु, कश्चन पटः गृहीतः, कस्यचन तस्य पटस्य यदा विच्छेदः क्रियते, पटः यदा पाट्यते, पाटने सति तत्र काचित् ध्वनिरुत्पन्ना भवति, कश्चन शब्दः उत्पन्नो भवति। किं वा, यदा वंशस्य विभागः क्रियते, वंशस्य कश्चन विभागः क्रियते, वंशस्य पाटनं क्रियते, तदा चट्चटा शब्दः उत्पन्नः भवति। तर्हि सोऽयं शब्दः या उत्पन्नः भवति, सः विभज्यमान अवयव द्रव्य संबंधी शब्द संतानः भवति। विभज्यमानः यः विभज्यमानं यद् अवयव द्रव्यमस्ति, तादृश द्रव्य संबंधी शब्द संतानः अयं भवति। परन्तु अयं तु यः वायुना शब्दः जायते, स शब्दः रूपवत् द्रव्याभिघाते असति। रूपवत् द्रव्यस्य अभिघातः नास्ति तदानीं जायते परणादिषु शब्दसन्तानः। यदा वायुश्चलति तदा परणादिषु शब्दः श्रूयते। तर्हि परणादिषु जायमानः अयं शब्दसन्तानः अवश्यमेव स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः भवेत्। तस्य शब्दसन्तानस्य स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यत्वं साध्यते। यथा तावत् दण्डाभिहत भेरी शब्दसन्तानस्य दण्डाभिहतः भेरी शब्दसन्तानः यथा भवति, तर्हि दण्डाभिहतः भेरी शब्दसन्तानः यदा भवति, सः भेरी शब्दसन्तानः यथा स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः भवति। दण्डेन यदा भेर्याः उपरि प्रहारः क्रियते, तदा तत्र ध्वनिर्जायते। सोऽयं ध्वनिः स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः भवति। स्पर्शवान् वेगवान् स्पर्शवद् वेगवद् यद्द्रव्यं तस्य द्रव्यस्य संयोगः तत्र जायते, तस्मादेव अयं ध्वनिः उत्पन्नः भवति। तथैव अत्रापि वायुना यदा संयोगे सति कश्चन शब्दसन्तानः उत्पन्नः भवति परणादिषु, सोऽयं शब्दसन्तानः स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः अवश्यमेव स्यात्। स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यः। तर्हि तस्य स्पर्शवद् वेगवद् द्रव्यसंयोगजन्यत्वं साध्यते। कोऽयं भवति सः, तर्हि सः वायुरेव। तद्द्रव्यं वायुरेव भवति, वायुद्रव्यमेव भवति। स्पर्शवद् वेगवद् द्रव्यं भवति वायुः, तस्य संयोगः यः तेन संयोगेन जन्यः अयं शब्दसन्तानः भवति। तदेव अत्र शब्देन अनुमीयते। धृत्यापि धृतिरपि भवति। नभसि कदाचित् तृणस्य वायौ स्थितिर्दृश्यते। वायुमाश्रित्य तृणः प्रवर्तितो भवति। तर्हि तृणादीनां या धृतिरस्ति, तूलं भवति यत्, तस्य तूलस्यापि धृतिः भवति वायौ। तूलमपि वायौ स्थितं भवति, दूरे गच्छति। तर्हि किं द्रव्यम् आश्रित्य तत्तूलं दूरे गच्छति? तर्हि तस्य तूलस्य या धृतिः, तथैव तृणस्य या धृतिः, पुनश्च आकाशे मेघः स्थितो भवति। मेघः कुत्र आश्रितः विद्यते? वायुमेव आश्रित्य मेघः स्थितो विद्यते। तर्हि तृण तूल मेघादीनां धृतिः स्पर्शवत् वेगवत् द्रव्य संयोग का हेतुका, अर्थात स्पर्शवत् वेगवत् द्रव्य संयोग हेतुका सा धृतिः स्यात्। कुतः? यथा
नौका धृतिर्भवति। कस्मात् कारणात् तस्याः धृतेः स्पर्शवद् वेगवद् द्रव्य संयोग हेतुकत्वं भवति, यतो हि सा धृतिः अस्मदादि अनधिष्ठित द्रव्य धृतिरस्ति। अस्माभिः अधिष्ठिता सा द्रव्य धृतिर्नास्ति, अस्माभिः तत् नैव ध्रियते, अपितु अस्मदादिभिः अनधिष्ठितं यद्द्रव्यं तत्र द्रव्ये सा धृतिरस्ति। यथा नौका धृतिः, जले नौका धृतिः यथा भवति, तर्हि जले नौका धृतिः यदा भवति सा नौका धृतिः जलमाश्रित्य तिष्ठति। तथैव वियति तृणतूल मेघादीनामपि धृतिर्भवति, तर्हि सा धृतिः किञ्चित् द्रव्यमाश्रित्य, किञ्चित् द्रव्यम् आधाररूपेण स्वीकृत्य स्थितं भवति। अतएव अनया रीत्यापि तस्य वायोः अनुमितिर्भवति। पुनश्च कंपेनापि अनुमीयते। कंपः अस्ति, तथा हि कंपः भवति, तस्य कंपस्यापि तयैव रीत्या स्पर्शवत् सोऽयं रूपवत् द्रव्या नभिघाते, असति रूपवत् द्रव्याभिघाते पर्णादिषु यः कंपः स कंपः स्पर्शवद् वेगवद् द्रव्य संयोगजन्यः। स्पर्शवद् वेगवद् द्रव्य संयोगजन्यः कंपत्वात्। दण्डाभिहत तत्रापि कंपवत्, दण्डाभिहत कंपवत्। दण्डेन यदा दण्डसंयोगेन कश्चन कंपः जायते, तथैव वायुनापि कंपः जायते। तर्हि सोऽयं कंपः असति रूपवद् द्रव्याभिघाते जायमानः स्पर्शवद् वेगवद् द्रव्य संयोगजन्यः भवेत् इति आवश्यकम्। तर्हि स्पर्शवद् वेगवद् द्रव्य संयोगजन्यत्वं साध्यते। स्पर्शवद् वेगवद् द्रव्य संयोगं कीदृशं तद्द्रव्यमस्ति यत् स्पर्शवदस्ति वेगवदस्ति, यस्य संयोगेन इदं जायते। तर्हि तद्द्रव्यं वस्तुतः स्पर्शवत् वेगवद् द्रव्यं वायुरूपं द्रव्यमेव भवति। तद्द्रव्य संयोगजन्यं जन्यः अयं कंपः विद्यते इति रीत्यापि वायोः सिद्धिर्भवति। तदेव अत्राह वायुर्हि स्पर्श शब्द धृतिकंपैरनुमीयते। कथं तावत् स्वयमाह विजातीय स्पर्शेन विलक्षण शब्देन, तर्हि विजातीय स्पर्शः भवति वायोः। जलस्य स्पर्शः भिन्नः, तेजसः स्पर्शः भिन्नः, पृथिव्याः स्पर्शः अपि भिन्नः, वायोः स्पर्शस्तु विलक्षणः। एभ्यः सर्वेभ्यः विजातीयः भवति। कथं वैजात्यम् अवगन्तुं शक्यते एवं, यतो हि जलस्य स्पर्शः सः शीतस्पर्शः, तेजसः स्पर्शः उष्णस्पर्शः, पृथिव्याः स्पर्शः यः भवति सः पाकजः स्पर्शः भवति, अनुष्णाशीतः पाकजः स्पर्शः। जलस्य वायोस्तु अनुष्णाशीतः अपाकजः स्पर्शः, तर्हि विजातीय स्पर्शः अस्ति। पुनश्च विलक्षणः शब्दः उत्पन्नो भवति वायुना। तृणादीनां धृत्या शाखादीनां कंपेन, शाखादीनां यत् कंपनं भवति तत् कंपनमपि स्पर्शवद् वेगवद् द्रव्य संयोगजन्यं भवेत् इति रीत्या वायोरनुमितिः क्रियते। तदेवाह अत्र मुक्तावल्याम्। इदानीं तावत् केषाञ्चन एवं मतं भवति, भवान् कथम् एवं ब्रवीति यत् वायुः प्रत्यक्षः नास्ति। वायुस्तु प्रत्यक्षः, यतो हि यथा तावत् घटस्य चक्षुषा प्रत्यक्षं क्रियते, यथा तावत् प्रभायाः चक्षुषा प्रत्यक्षं भवति, तथैव वायोरपि त्वगिन्द्रियेण प्रत्यक्षं भवति। तर्हि वायोः प्रत्यक्षं भवति त्वगिन्द्रियेण इति कुतो न स्वीक्रियते? तत्राह यथा च वायुर्न प्रत्यक्षस्तथा अग्रे वक्ष्यते। तत्र नैयायिकानाम् एषः सिद्धान्तः विद्यते यद् वायुः प्रत्यक्षः न भवति। कथं किमर्थं वायुः प्रत्यक्षो न भवति? तत्र कारणमिदं प्रोच्यते। तस्य इदानीं व्याख्यानं मया न विधीयते, यतो हि अग्रे
यदा तस्य स्वयमेव ग्रन्थकारेण एवं प्रोक्तम् अग्रे वक्ष्यते इति। तर्हि यदा अग्रे ग्रन्थकारः वक्ष्यति तदानीमेव अहमपि तत् व्याख्यास्यामि, परन्तु अत्यन्तं संक्षेपेण एतद् वदामि यत् नैयायिकाः एवं ब्रुवते यत् प्रत्यक्षं प्रति उद्भूतरूपवत्वं कारणं। तर्हि द्रव्य प्रत्यक्षं प्रति पुनश्च सर्वमपि प्रत्यक्षम् उद्भूतरूपवशादेव भवति इति न, अपि तु बाह्यलौकिकप्रत्यक्षं प्रति, बाह्येन्द्रियजन्य लौकिकप्रत्यक्षं प्रति उद्भूतरूपवत्वं कारणं भवति। अनया रीत्या यदि लौकिक बाह्येन्द्रियजन्य लौकिकप्रत्यक्षं प्रति उद्भूतरूपवत्वं कारणं भवति, तर्हि वायौ तु रूपं नास्ति, तर्हि उद्भूतरूपस्य का कथा? उद्भूतरूपमपि तत्र नास्ति। तर्हि वायौ यदि रूपं नास्ति तर्हि बाह्येन्द्रियजन्यलौकिकप्रत्यक्षं कथं भवेत् इति रीत्या वायोः प्रत्यक्षं न भवति इति नैयायिकाः वदन्ति। परन्तु तत्र नव्यनैयायिकैः अयं मार्गः आविष्कृतः यत् लौकिक बाह्येन्द्रियजन्य लौकिक प्रत्यक्षं प्रति रूपवत्वं कारणमेव न भवति, अपि तु चाक्षुषलौकिक प्रत्यक्षं प्रति उद्भूतरूपवत्वं कारणं भवति। पुनश्च स्पार्शनलौकिक प्रत्यक्षं प्रति उद्भूतस्पर्शवत्वं कारणं भवति। तर्हि अनया रीत्या द्रव्य प्रत्यक्षं प्रति सामान्यतया द्रव्यलौकिक बाह्येन्द्रियजन्य प्रत्यक्षं प्रति रूपवत्वस्य स्पर्शवत्वस्य च कारणत्वं न भवति, अतएव वायोरपि प्रत्यक्षता भवति इति नव्यनैयायिकाः वदन्ति। ते एवं वदन्ति यत् वायोः स्पर्शन प्रत्यक्षं भवति, द्रव्य स्पार्शन प्रत्यक्षं प्रति उद्भूतस्पर्शवत्वं कारणं। तर्हि एतत् सर्वं विवेचनम् अग्रे आयास्यति, अतएव तदानीमेव व्याख्यास्यते। इदानीं तु अत्यन्तं संक्षेपेण एतदेव उक्त्वा अग्रे चलामि। पूर्ववदिति पूर्ववत् नित्यतादि उक्तम्। तर्हि पूर्ववत् नाम वायुर्द्विविधः, नित्यो अनित्यश्च, परमाणुरूपो नित्यस्तदन्यो अनित्यो अवयव संवेतश्च। एतत् सर्वं पूर्वं यथा प्रतिपादितमासीत् तथैव। जलविषये पृथिवीविषये यथा प्रतिपादितं, तेजोविषये यथा प्रतिपादितं तथैव। एतेषां सर्वेणामपि नित्यानित्यभेदेन द्वैविध्यं भवति, वायोरपि नित्यानित्यभेदेन द्वैविध्यं भवति। तत्रापि परमाणुरूपो यो वायोः स नित्यः भवति पूर्ववत्। पुनश्च अवयवसंवेतः यः भवति तदन्यः भवति, यः परमाणुभिन्नः भवति वायुः सः अवयवसंवेतः भवति, अनित्यश्च भवति इति अभिप्रायः। पुनश्च सोऽयम् अनित्यः वायुः त्रिविधः। कथं त्रैविध्यं? शरीरेन्द्रिय विषयभेदात्। तर्हि अनया रीत्या त्रैविध्यं भवति। शरीरम् एकं, शरीरं भवति, इन्द्रियं भवति, विषयश्च। शरीरेन्द्रिय विषयभेदात्। तत्र शरीरम् अयोनिजं पिशाचादीनां। शरीरं कीदृशं भवति? पिशाचादीनां शरीरं भवति अयोनिजम्। तत्र पिशाचादीनां या योनिः सा योनिः भोगयोनिरिति उच्यते, भोगशरीरम्। तर्हि भोगायतनं शरीरमिति प्रोच्यते। तर्हि भोगायतनं शरीरम् अस्ति चेत् तर्हि तस्य शरीरस्य जन्यत्वम् अपेक्षितं, भोगसाधनत्वं, भोगाधारत्वं, तदवच्छेदेनैव भोगसद्भावः अपेक्षितः। तर्हि पिशाचादीनां यत् शरीरमस्ति तत् शरीरम् अयोनिजं भवति। अयोनिजं नाम योनेः न जातं भवति। योनेः जातं योनिजं, योनिजभिन्नं यद् भवति तद् अयोनिजम् उच्यते। तर्हि पिशाचादीनां शरीरम् अयोनिजं भवति। परन्तु अत्र एवं प्रोच्यते, परन्तु जलीयतैजसवायवीयशरीराणां पार्थिवभागोपष्टम्भाद् उपभोगक्षमत्वं जलादीनां प्राधान्यात् जलीयत्वादिकमिति। तर्हि तत्र प्रश्नः एवं भवति, एवं प्रसिद्धिरस्ति अस्माकं शरीरविषये यत् पाञ्चभौतिकमिदं शरीरं भवति। तर्हि
जलीयं यत् शरीरं तदपि पाञ्चभौतिकं भवेत्, तैजसं यत् शरीरं तदपि पाञ्चभौतिकं भवेत्, वायवीयं यत् शरीरं तदपि पाञ्चभौतिकं भवेत्। तर्हि अनया रीत्या पाञ्चभौतिकं शरीरं भवेत्। भवांस्तु वदति पार्थिवं किमपि शरीरं भवति, जलीयं किमपि शरीरं भवति, तैजसं किमपि शरीरं भवति, पुनश्च किमपि शरीरं वायवीयं भवति। तर्हि एवं यथा भवान् वदति, तर्हि किम् एवं कथनस्य अयम् अभिप्रायः अस्ति यत् जलीयं शरीरं तत्सर्वथा जलीयमेव भवति, तत्र जलातिरिक्तं किमपि नैव अपेक्षितं भवति। किं वा यत् तैजसं शरीरं तत्र तत्सर्वमपि तेजोभागादेव उत्पन्नं भवति, किमपि अन्यत् तत्र नास्ति। वायवीयशरीरेपि तथैव। किं यद्येवं स्यात् तर्हि भोग उपभोगक्षमत्वमेव न भवेत्। उपभोगक्षमत्वं तदानीमेव भवेत् यदि सर्वेषाम् एतेषां द्रव्याणां भागास्तत्र भवन्तु। तर्हि कथम् एतद् भवान् वदति? तत्राह एवं न वयं कथयामः यत् जलीयतैजसवायवीयशरीराणां सर्वथापि पार्थिवभागराहित्यमस्ति। यतोहि तत्रापि पार्थिवः भागस्तु विद्यते। पार्थिवभागोपष्टम्भादेव तेषां शरीराणाम् उपभोगक्षमत्वं भवति। परन्तु इदं तावद् अवगन्तव्यं, पार्थिवे शरीरे पृथिवीभागस्यैव प्राधान्यं, जलीयशरीरे जलभागस्यैव प्राधान्यं, तैजसशरीरे तेजोभागस्यैव प्राधान्यं, वायवीयशरीरे वायुभागस्यैव प्राधान्यम् इति अवगन्तव्यम्। तस्मात् प्राधान्यात् तेषां जलीयत्वादिप्रवादः विद्यते। तथा च एतानि सर्वाणि, तथा च एवम् अवगन्तव्यं यत् समवायिकारणत्वं यथा पार्थिवशरीरं तत्र समवायिकारणत्वं पृथिव्याः भवति, तैजसं शरीरं तत्र समवायिकारणत्वं तेजोभागस्य भवति, जलीयशरीरे समवायिकारणत्वं जलभागस्य भवति, वायवीयशरीरे वायोः समवायिकारणत्वं भवति। परन्तु तत्र अन्येषां तु निमित्तकारणता भवति इति अवगन्तव्यं। तदेव अत्र प्राधान्यात् जलीयत्वादिकम्। अत्रयो विशेषः तमाह। तत्र तावत् यः विशेषः अस्ति वायौ तं विशेषमाह। देहव्यापि त्वगिन्द्रियं, देहव्यापी इति शरीरव्यापकं स्पर्शग्राहकम् इन्द्रियं त्वक्। शरीरव्यापकं स्पर्शग्राहकं यदिन्द्रियं तदिन्द्रियं त्वक् भवति। तच्च वायवीयं रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात्। तर्हि शरीरव्यापकं स्पर्शग्राहकम् इन्द्रियं भवति यत् तदिन्द्रियं त्वगिन्द्रियम् अस्ति। तच्च कुतः वायवीयम् अस्ति इति अत्रापि इति प्रश्ने अत्रापि पूर्ववदेव तस्य वायवीयत्वम् अनुमीयते। यथा घ्राणस्य पार्थिवत्वम् अनुमितं, यथा रसनेन्द्रियस्य जलीयत्वम् अनुमितं, यथा चक्षुरिन्द्रियस्य तैजसत्वं, तथैव अत्रापि त्वगिन्द्रियस्य वायवीयत्वम् अनुमीयते। कथं तावत्? त्वगिन्द्रियं वायवीयं स्पर्शादिषु मध्ये रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात्। अंगसंगिसलिलशैत्याभिव्यञ्जकपवनव्यजनवत्, व्यजनपवनवत्। तथा च एवं प्रोक्तं, यथा पश्यतु, अंगसंगि यत् सलिलं तस्य सलिलस्य शैत्यं तावत्कालम् अभिव्यक्तं न भवति, तथा यावत्कालं वायुसंपर्कः न भवति। अंगे संगतं यत् सलिलं तस्य सलिलस्य शैत्यम् अभिव्यक्तं भवति यदा तावत् व्यजनपवनस्य संपर्कः भवति। व्यजनपवनस्य संपर्कः यदा भवति तदा तु तत्र एतत् लभ्यते, एतत् प्रतीयते। तस्य शैत्यं, तस्य शीतस्पर्शः अभिव्यक्तः भवति।
तदेवाह रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् अंगसंगी सलिल शैत्याभिव्यञ्जक व्यजन पवनवत्। तर्हि तत्र व्यजनपवनं तु वायवीयमेव, तद्व्यजनपवनम् अंगसंगी सलिल शैत्याभिव्यञ्जकमस्ति। तथैव त्वगिन्द्रियं तावत् स्पर्शस्यैव अभिव्यञ्जकमस्ति, अन्यस्य कस्यचन अभिव्यञ्जकं नास्ति। तर्हि अस्यापि वायवीयत्वमेव युक्तं भवति। तदेवाह वायवीयं रूपादिषु मध्ये स्पर्शस्यैव अभिव्यञ्जकत्वात् अंगसंगी सलिल शैत्याभिव्यञ्जक व्यजन पवनवत्। अग्रे पुनः इन्द्रियं निरूप्य विषयं निरूपयितुम् आरभते। विषयं दर्शयति प्राणादिरिति। प्राणादिस्तु महावायु पर्यन्तो विषयो मतः। प्राणादारभ्य महावायुपर्यन्तः विषयः भवति। महावायुपर्यन्तः अस्य विषयः भवति वायोः। यद्यपि अनित्यो वायुश्चतुर्विधस्तस्य च चतुर्थी विधा प्राणादिरित्युक्तमाकरे तथापि संक्षेपादेव त्रैविध्यमुक्तम्। यद्यपि अत्र आकरे नाम प्रशस्तपादभाष्ये तत्र अत्र तु त्रैविध्यं प्रतिपादितं वायोः। एवमुक्तं यत् शरीरेन्द्रियविषयभेदात् वायोस्त्रैविध्यम्, परन्तु प्रशस्तपादभाष्ये एवं प्रतिपादितमस्ति यत् शरीरेन्द्रियविषयप्राणभेदात् वायोश्चतुर्विधत्वम्। वायुश्चतुर्विधः शरीरेन्द्रियविषयप्राणभेदात्। यतोहि प्राणस्य तावत् शरीरत्वं नास्ति, इन्द्रियत्वं नास्ति, विषयत्वमपि नास्ति, अपि तु तस्य किञ्चित् विलक्षणता अस्ति। प्राणस्य उपभोगः न भवति, उपभोगविषयस्तावद् विषय इत्युच्यते। उपभोगस्य यः विषयः स एव विषय इत्युच्यते। तर्हि उपभोगस्य यः विषयः स विषय इत्युच्यते, परन्तु सः उपभोगस्य विषयो न भवति। इन्द्रियमपि प्राणो न भवति। तर्हि प्राणानाम् इन्द्रियता न भवति, अतएव प्राणानां विषयतापि न भवति, शरीररूपतापि न भवति। अतएव प्राणानां पृथक् परिगणनं कृतमस्ति आकरे प्रशस्तपादभाष्यादिषु ग्रन्थेषु। अत्र भवान् तत्र त्रैविध्यमेव प्रतिपादयति, अर्थात् शरीरेन्द्रियभेदात् वायूनां त्रैविध्यं भवति इति भवान् प्रतिपादयति। तर्हि न्यूनता भवेत्। तां न्यूनतां परिहर्तुम् आह अत्र वस्तुतः प्राणादीनामपि विषये एव अन्तर्भावः। तर्हि प्राणादीनामपि विषये एव अन्तर्भावः भवति। अतएव अत्र चातुर्विध्यं वायोर्न प्रतिपादितम्, अनित्यवायोः न प्रतिपादितम्। तदेव अत्र प्रोच्यते यद्यपि अनित्यो वायुश्चतुर्विधस्तस्य चतुर्थी विधा प्राणादिः इत्युक्तमाकरे तथापि संक्षेपादेव त्रैविध्यम् उक्तम्। संक्षेपात्, यतोहि पूर्वमेव प्रोक्तमस्ति कुतः ग्रन्थोऽयं विनिर्मितः इति पूर्वमेव प्रतिपादितमासीत् यत् मङ्गलाचरणावसरे राजीवदयावशं वद इति निजनिर्मितकारिकावलीभिरतिसंक्षिप्तचिरन्तनोक्तिभिः। तर्हि अतिसंक्षिप्तचिरन्तनोक्तिभिः विशदीकर्माणि कौतुकान्यन् राजीवदयावशं वद इति प्रतिपादितमस्ति। अतएव अत्र तथा विस्तारः न कृतः, किन्तु केवलं त्रैविध्यमेव प्रतिपादितं। संक्षेपादेव त्रैविध्यमुक्तं। प्राणस्त्वेक एव हृदादिस्नानास्थानवशात् मुखनिर्गमनादि नानाक्रियाभेदाच्च नाना संज्ञां लभते। प्राणस्तु यद्यपि एक एव भवति, परन्तु एकोऽपि प्राणः हृदादि नानास्थानवशात्,
हृदये यदा तिष्ठति तथा च प्रोक्तमस्ति अमरकोशे हृदि प्राणो गुदेपानः समानो नाभिसंस्थितः उदानः कंठदेशे स्यात् व्यानः सर्वशरीरगः इति रीत्या पंचानां वायूनां तत्र विभागः प्रतिपादितः अस्ति। हृदि देशे यः विद्यते स प्राणवायुः, गुदादेशे यः वायुः सः अपानवायुः, नाभिदेशे स्थितः वायुः समानवायुः, कंठदेशस्थितो वायुः उदानः, सर्वशरीरगः वायुः व्यानः इति रीत्या वायूनां प्राणस्य प्राणादीनां पंचविधत्वं तत्र प्रतिपादितमस्ति। तर्हि पंचविधत्वं तत् प्रतिपादितम्। अत्र तु भवान् प्राणादिस्तु इति कृत्वा प्राणस्य एकविधता एव प्रतिपादिता। तर्हि तत्र तदेव उच्यते वस्तुतः प्राणः एक एव, स एक एव प्राणः हृदादि नानास्थानवशात् उपाधिवशात्, तदेव उक्तमत्र उपाधिवशात् नाना संज्ञां लभते। यथा एक एव जनः उपाधिवशात् भ्राता अपि भवति, पिता अपि भवति, पतिरपि भवति, विद्यार्थी अपि भवति, अध्यापकोऽपि भवति। तथैव एक एव वायुः उपाधिवशात् भिन्नाः संज्ञाः लभते। तर्हि स वायुः यदा हृदय देशे स्थितः भवति तदा प्राण इत्युच्यते, गुदादेशस्थितः स एव वायुः अपान इत्युच्यते, तथैव नाभिदेशस्थितः समानः इत्युच्यते, कंठदेशस्थितः उदानः, सर्वशरीरगः यदा भवति स व्यानवायुरित्युच्यते। तर्हि वस्तुतस्तु प्राणस्यैव एते सर्वे भेदाः सन्ति। एकस्यैव प्राणस्य नामान्तरमस्ति प्राणापान उदान समान व्यान भेदात्। तदेव प्राणस्तु एक एव हृदादि नानावस्थानवशात् मुख निर्गमनादि नाना क्रियाभेदाच्च। तत्र स्थानवशादपि पुनश्च नाना क्रियाः करोति। मुख निर्गमनादि नाना क्रियावल्भेदाच्च नाना संज्ञां लभते। तर्हि अत्रैव अद्य त्यजामि। धन्यवादः।